ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभ्रविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् 14 पाठे तत्र अस्माभिः कतिपये विचाराः पठिताः। वस्तुतः तत्र मुख्यतया विचारस्तु असिद्धवदत्राभात् इति सूत्रमादाय एव प्रवर्तते। तत्र नाम अत्र भ भूव अ इत्यवस्थायां तत्र झलां नैव अभ्यासे चर्चा इत्यनेन अभ्यासस्य यः झषवर्णः तस्य झषवर्णस्य भकारस्य स्थाने जश् इति वर्णः विहितः। स च जश्वर्णः बकारत्वेन तत्र अस्माकं सविधे लब्धः। ततः तत्र ब भूव अ इत्यवस्थायां तत्र उकः असिद्धत्वात् उमङः प्रसक्तिः स्यात्। तदर्थं तत्र सूत्रम् उक्तम् असिद्धवदत्राभात् इति। नाम इदं सूत्रम् अस्माभिः पठ्यमानं वर्तते। अस्य सूत्रस्य अस्माभिः उदाहरणं दृष्टं। तत्र आभात् इत्यस्य आदौ अर्थः उक्तः। इत ऊर्ध्वम् आपादपरिसमाप्तेः आभीयम् इति। नाम असिद्धवदत्राभात् इति सूत्रं यत्र वर्तते तस्मिन् सूत्रे तत्सूत्रं यत्र वर्तते ततः अग्रे श्नान्नलोपः इत्यादीनि यानि सूत्राणि वर्तन्ते ततः आरभ्य भ इत्यस्य अधिकारः यावत् पर्यन्तं भवति, अर्थात् चतुर्थपादस्य पादसमाप्तिं यावत् भवति तावत् पर्यन्तः यः भागः वर्तते सः भागः आभीयम् इत्युच्यते। ततः तत्र उक्तं नाम सूत्रार्थः दृष्टः। समानाश्रये तस्मिन् कर्तव्ये, तस्मिन् नाम आभीये कर्तव्ये, समानाश्रये आभीये कर्तव्ये तत् असिद्धं स्यात्। तत् किम् अर्थात् आभीयम् असिद्धं स्यात्। तत्रापि सामान्येन अस्माभिः अत्र प्रथमे स्तरे सरलतया इत्थमवगन्तुं शक्येत यत् प्रथमतया प्राप्तम् आभीयं भवति तत् आभीयम् अत्र असिद्धं भवति इति तत्र वक्तव्यं भवति इति अस्माभिः तत्र सूत्रार्थः दृष्टः। तदनन्तरम् अस्य उदाहरणद्वयम् अपि दृष्टं। यतोहि प्रकृते तु बभूव इति अस्य वस्तुतः उदाहरणं न भवति, परन्तु अत्र तस्य प्राप्तिः जायते। नाम असिद्धवदत्राभात् इति या व्यवस्था उक्ता वर्तते तस्याः व्यवस्थायाः अथवा असिद्धवदत्राभात् इत्यस्य सूत्रस्य अत्र सम्प्राप्तिः भवति। समीचीनं। तर्हि तत्र प्राप्तौ सत्यां बभूव इत्यत्र उक् न स्यात् उवङ् स्यात्। तत्तु अस्माभिः यद्यपि उक्तमेव, परन्तु कथं स्यात् सूत्रस्य तत्र सङ्गतिः कथं वर्तते इति एतदर्थम् अस्य सूत्रस्य उदाहरणद्वयम् अस्माभिः दृष्टं। तद् अद्यापि पुनः सूक्ष्मतया स्मरिष्यते। तत् स्मृत्वा वयम् अग्रे गमिष्यामः। अग्रे नाम तत्र व्याख्यायां दलप्रयोजनानि अथवा सूत्रस्य अर्थः अस्माकं सविधे कथं कथं लब्धः वर्तते इत्येतस्मिन् विषये वयम् अग्रे द्रक्ष्यामः। एधीशाधि इत्युक्तं। तत्र उक्तं यत् एधि इत्यत्र नाम अस् इति धातोः परतः
सिप प्रत्ययः भवति तस्य स्थाने हि इति आदेशः भवति, तस्य स्थाने धि इति आदेशः भवति। धि इति शास्त्रविधायकं सूत्रं भवति हुझल्भ्यो हेर्धिः। सी स्थाने हि भवति। तत्र हि नाम हि यदा परतः भवति तस्याम् अवस्थायामेव अस् इत्यस्य स्थाने ए इति आदेशः भवति। किञ्च शास् इत्यस्य स्थाने औ इति आदेशः भवति। कदा? यदा हि इति परतः भवति। अतः हि इति परतः एदादेशे अर्थात् अस् इति धातोः एदादेशे शास् इति च धातोः स्थाने शा इति आदेशे सति ए हि शा हि इत्यवस्थायां तत्र हुझल्भ्यो हेर्धिः इत्यनेन सूत्रेण हि इत्यस्य धित्वं न स्यात्। कुतः? यतो हि तत्र झलन्तत्वं न लभ्यते। ए इति आदेशानन्तरं नाम अस् धातोः स्थाने ए इति आदेशानन्तरं शास् इति धातोः च स्थाने तत्र शा इति आदेशानन्तरं झलन्तत्वाभावात् उभयोः स्वरान्तत्वात् हि इत्यस्य स्थाने धि इति आदेशः न स्यात्। यच्च झलन्तत्वं हुझल्भ्यो हेर्धिः इत्यस्य कृते अपेक्षितं भवति। अतः तत्र उच्यते किं यत् भोः प्रकृते हुझल्भ्यो हेर्धिः इत्यस्य आभीये कर्तव्ये इत्यस्मिन् आभीये कर्तव्ये तत्र पूर्वं विहितस्य एत्वरूपस्य आभीयस्य अपि च क्व ए हि इत्यत्र अपि च पूर्वं विहितस्य शा रूपस्य आभीयस्य क्व शा हि इत्यत्र असिद्धत्वं भवति, असिद्धवत्वं भवति। सर्वात्मना असिद्धत्वम् इति नोच्यते, असिद्धवत्वं भवति। असिद्धवत्वं यदि भवति तर्हि हुझल्भ्यो हेर्धिः इति तत्र झलन्तत्वमेव पश्यति। झलन्तत्वे सति ततः झलन्तात् परतः तत्र हि लभ्यते, तस्य स्थाने धि भवति। एदिशाधिः इति रूपद्वयं सिद्धं भवति इति अस्माभिः तत्र पठितम्। उदाहरणद्वयम् अस्य सूत्रस्य स्वीकृत्य चर्चा कृता। अन्यथा इष्टन्न सिद्ध्यति। एहि शाहि इत्येव रूपद्वयं भवति स्म, यत्तु अनिष्टं वर्तते लोटि मध्यमपुरुषस्य एकवचने। समीचीनं। ततः वयम् अग्रे पठिष्यामः अधुना अग्रिमं पाठं। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तयः इत्थमासन्। अत्र घ्वसोरिद्धावभ्यासलोपश्च इति अस्तेः एत्वस्य शाहौ इति शास्तेः शाभावस्य च आभीयत्वेन असिद्धत्वात् हुझल्भ्यो हेर्धिः इति हेः धित्वम् आभीयं प्रवर्तते इति। एवं खलु। इतः अग्रे द्रष्टव्यं वर्तते। एतावान् विषयः अस्माभिः भुहादिप्रकरणस्यास्य 14 पाठे पठितः। अधुना तावत् प्रकरणस्यास्य 15 पाठः अत्र अग्रे भवति आरब्धः। तत्र उच्यते अग्रे अधुना तथा जङ्घहि इत्याद्यप्युदाहरणम्। वयम् इदम् उदाहरणमपि अत्र विचारयामः। जङ्घहि इति। समीचीनं। तत्र जङ्घहि इत्यस्य रूपसिद्धेः विषये किञ्चित् अस्माभिः चिन्तनीयं। ततः परं जङ्घहि इत्यत्र कथम् असिद्धवदत्रावहात् इत्यनेन व्यवस्था क्रियते इति द्रष्टव्यं वर्तते।
सूत्रार्थः बुद्धौ भवेत्। समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात्। समानाश्रये तस्मिन् कर्तव्ये नाम आभीये कर्तव्ये। समानस्य आश्रयस्य यदा विषयः भविष्यति तदा यद्यदाभीयं प्राप्यमाणं वर्तते तत्तत् आभीयम् एकमेव निमित्तम् आश्रित्य प्राप्यमाणं स्यात् इति विषयः स्वतः स्फुटः भवति। सूत्रे अत्र इत्यनेन च तत्र समानाश्रयार्थः लब्धः भवति इति भाष्यस्य पङ्क्तयः अस्माभिः व्याख्यायां गतपाठे पठिताः। तर्हि जङ्घहि इत्याद्यप्युदाहरणं कथयति अग्रे। हन् धातोः यङ् लुङन्तात् कः धातुः वर्तते? यङ् लुङन्तः। हन् इति धातुः वर्तते। तत्रापि कथयति लोण् मध्यमपुरुषैकवचने सिपः हि भावः। नाम लोट् लकारः मध्यमपुरुषः एकवचनं च तत्र वर्तते। तत्र सि इत्यस्य स्थाने हि आदेशः भवति। एवं खलु? अग्रे कथयति नलोपस्य आभीयस्य असिद्धत्वात् अतो हेः इति आभीयो लुक् न भवति इति। इदानीम् अत्र आदौ सरलतया जङ्घहि इत्यस्य रूपसिद्धिः विचारणीया। प्रकृते हन् इति धातुः भवति, तस्मात् यङ् इति प्रत्ययः क्रियते। यङ् लुकि तत्र यङोचि च इत्यनेन तस्य यङः लोपः एव भवति। एवं खलु? तत्र यङ् लुक् प्रकरणे अस्माभिः विस्तरेण पठिष्यते। यङः लुङ् भवति अचि प्रत्ययपरतः यङोचि च इति तत्र उच्यते, नाम सूत्रस्य अर्थः वर्तते। तर्हि तत्र यङि परतः नाम यङ् लुकि परतः द्वित्वं भवति धातोः हन् हन् इति। ततः प्रकृते अभ्यासकार्यं भवति हलादिशेषः ह हन्। तदनन्तरं नुगतोनुनासिकान्तस्य इत्यनेन सूत्रेण अभ्यासस्य नुगागमः भवति। ह न हन् इत्येव स्थितिः लभ्यते। अभ्यासस्य यः हकारः वर्तते तस्य कोहोश्चुः इत्यनेन आदौ झकारः आगच्छति। तस्य अभ्यासे चर्च इति चर्त्वेन तत्र चर्त्वेन न जष्ट्वेन तत्र झकारस्य जकारः आगच्छति। एवं खलु? जष्टुं भवति। तत्र झकारस्य सत्यं जष्ट्वेन जकारस्य स्थाने जकारः लभ्यते। अतः ज न हन् इति लभ्यते। नकारः यः वर्तते प्रथमः नकारः तस्य अनुस्वारः भवति, परसवर्णत्वं भवति। परन्तु ततः अपि पूर्वं यः हन् इत्यस्य हकारः वर्तते तस्य स्थाने अभ्यासाच्च इत्यनेन कुत्वं भवति, अर्थात् हकारस्य स्थाने घकारः आगच्छति। अतः ज न घन् प्रथमनकारस्य तदेव अधुना अनुस्वारः भवति, ततः परसवर्णत्वं भवति। जङ्घन् जङ्घन् इति यङ् लुङन्तात् धातोः तत्र आदौ सिप् प्रत्ययः भवति, तस्य स्थाने हि इति च आदेशः भवति। जङ्घन् हि जङ्घन् हि इत्यवस्थायां जङ्घन् इत्यस्य यः नकारः वर्तते तस्य नकारस्य स्थाने तत्र नाम तस्य लोपः भवति। केन? अनुदात्तोपदेशवनतनोत्यादीनाम् अनुनासिकलोपो झलिङ् इत्यनेन। तर्हि किम् अवशिष्यते? जङ्घहि इति रूपं तत्र उपलब्धं भवति। एवं खलु? सी स्थाने हि इति भवति। इति रूपसिद्धिः सामान्यतया विचारिता। विस्तरेण रूपसिद्धिः अत्र
यङ्लुवन्तप्रकरणे अस्माभिः पठिष्यते। तत्र इतोपि विषयः स्पष्टतां यास्यति। समीचीनम्। अतः तत्र इदानीं पश्यन्तु, असिद्धवदत्राभात् इति तत्र किम् उच्यमानं वर्तते, कथयति हन् धातोः यङ्लुवन्तात् लोण् मध्यमपुरुषैकवचने अर्थात् लोट् लकारस्य मध्यमपुरुषस्य एकवचने सिपः हि भावः खलु, सेर्षेप् इत्यस्य स्थाने हि भवति। का स्थितिः जायते, जङ्घन् हि कथयति अनुदात्तोपदेशवर्णितुनोत्यादिनाम् अनुनासिकलोपचलिङ्गिति इति अधुनैव यत् सूत्रं प्रक्रियावेलायाम् अस्माभिः दृष्टम् इति नलोपस्य आभीयस्य असिद्धत्वात्। नलोपः यः जातः वर्तते, केन विहितः वर्तते, अनुदात्तोपदेश इत्यादिना सूत्रेण। तत् सूत्रं कः वर्तते, षष्ठाध्यायस्य चतुर्थे पादे एव वर्तते। तत्रापि कथितम् इदं सूत्रम् इति चेत् 37 इदं सूत्रं भवति। एवं खलु, कथयति नलोपस्य आभीयस्य असिद्धत्वात्। एवं खलु, अतो हेः इति आभियो लुक् न भवति, आभियो लुङ् न भवति। अर्थात् नलोपः यः वर्तते, नाम नकारस्य यः लोपः जातः वर्तते, जङ्घन् इत्यत्र जङ्घन् हि इत्यवस्थायां यः नलोपः जातः वर्तते तस्य नलोपस्य असिद्धवत्वं भवति। अर्थात् नकारस्य तत्र लोपः न जातः वर्तते, नकारः तत्र अस्ति एव। जङ्घन् हि इत्यनयोः मध्ये नकारः अस्ति एव। नकारः अस्ति यदि तर्हि तत्र नकारव्यवधानं भवति। नकारव्यवधानं भवति इति कारणादेव अतो हेः इति आभियो लुङ् न भवति इति तत्र उच्यते। अतो हेः अदन्तात् परतः यः हि इति अस्ति तस्य हि इत्यस्य लोपः भवति। इदमपि एकम् आभीयमेव वर्तते। पञ्चाधिकशततमं सूत्रम् इदं वर्तते। किम्, अतो हेः इति। एवं खलु, तर्हि तत्र उच्यते नलोप तदेव नाम अनुदात्तोपदेशे इति नलोपस्य आभीयस्य असिद्धत्वात्, नाम नलोपः अत्र असिद्धः कृतः। अतो हेः इत्यनेन अत्र नलोपस्य असिद्धत्वे सति आभीयस्य लुक् कर्तुं न शक्तम्। नकारव्यवधानात्। अतः अनुदात्तोपदेश इत्यादि सूत्रस्य प्रकृते असिद्धवत्वात् अतो हेः इत्यस्य इत्यनेन सूत्रेण मध्ये नकारव्यवधानदर्शनात् प्रकृते हि इत्यस्य लोपः न भवति। अतः रूपं तु प्रकृते जङ्घहि इत्येव भवति। अन्यथा जङ्घङ्घि इति किमपि अनिष्टरूपम् अत्र सिद्ध्यति स्म। सम्यक्। ततः अग्रे कथयति समानाश्रये इति किम् इति पृच्छते। नाम समानाश्रयः अपेक्षितः। समानाश्रयः यदि नास्ति तर्हि असिद्धवदत्राभात् इति न प्रवर्तते। तत्र उदाह्रियते पपुषः इति। एवं खलु, पपुषः इति रूपं साध्यते। द्वितीयाविभक्तेः बहुवचनान्तम् इदं रूपं भवति। अस्मिन् विषये वयं तत्र सामान्येन अत्र चर्चां करिष्यामः। कथयति पपुषः इत्यत्र पाधातोः लिटः क्सौ, लिटः क्वसौ, क्वसुः इति प्रत्ययः भवति, परन्तु धातुः कः, पा इति भवति। पाधातोः लिटः क्वसौ का स्थितिः जायते, पा लिट्, लिटः स्थाने क्वसु इति प्रत्ययः, कृतप्रत्ययः, कृतसंज्ञकः। एवं खलु, तस्य वस् इति अवशिष्यते। ततः लिटिधातोरनभ्यासस्य इति द्वित्वं भवति। पापा वस्, अभ्यासहरस्वे
प पा वस् क्वस्वन्तात् द्वितीया बहुवचने का स्थितिः जायते प पा वस् इति खलु जायते श्यसि नाम द्वितीया बहुवचने इदानीं वसन्तस्य प्रातिपदिकसंज्ञा तु भवत्येव खलु अतः द्वितीया विभक्तेः बहुवचने तत्र शस् प्रत्ययः उत्पद्यते अतः प पा वस् शस् शसः अस् अवशिष्यते वसन्तस्य तत्र प्रातिपदिकत्वं भवति अतः शस् आगच्छति तर्हि प पा वस् शस् इति स्थितिः भवति कथयति शसि वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणं भवति एवं खलु तत्र वस् इत्यस्य यः उकारः वर्तते तस्य स्थाने नैव वस् इत्यस्य वकारः यः वर्तते तस्य वकारस्य स्थाने उ इति सम्प्रसारणवर्णः आगच्छति एवं किल ततः परं स्थितिः का जायते तत्र नाम प पा उ अस् अस् एवं खलु सम्प्रसारणाच्च पूर्वरूपं प पा उस् अस् समीचीनं ततः आतोलोप इति च इति एकं सूत्रं किं तेन उच्यते अजाद्योः आर्धधातुकयोः ङिदिटोः परतः आतः लोपः स्यात् नाम तादृशः कश्चन ङित् वर्णः परतः यदा भवति कश्चन च तादृशः इट् यदा परतः भवति ङिदिटोः इत्युक्तं तत्र ङित् इति नाम कित्वं तस्य अपेक्षितं प्रकृते कित्वं वर्तते एव कस्य क्वसु इत्यस्मात् लब्धः यः वस् इति वर्तते अथवा वसु इति लभ्यते तस्य यतोहि सः कित् अस्ति एव अतः आतोलोप इति च इत्यनेन प पा इत्यत्र पा तत्रापि पा इत्यत्र पकारात् परतः यः आकारः वर्तते तस्य आकारस्य स्थाने नाम तस्य आ इत्यस्य लोपः क्रियते प प उस् अस् एवं खलु पपुस् अस् पपुस् इत्यत्र सकारस्य षत्वमपि भवति प्रत्ययावयवः अस्ति इति कृत्वा तत्र आदेशप्रत्ययोः इत्यनेन षत्वं भवति पपुष् अस् पपुषस् सस्य ऋत्वे विसर्गे सति पपुषः इति द्वितीया विभक्तेः बहुवचने इदं रूपं सिद्धं भवति सम्यक् अत्र पश्यन्तु अधुना किं कथयति पपुषः इत्यत्र पाधातोः लिटः क्वसौ नाम पाधातुः यः वर्तते आम् शसि लिटः क्वसौ लिटिधातुरभ्यासति द्वित्वे अभ्यासः ह्रस्वे क्वस्वन्तात् द्वितीया बहुवचने शसि वसोः सम्प्रसारणम् आभीयं नाम वसोः सम्प्रसारणम् इति यदाभीयं वर्तते आतो लोप इति च इति आल्लोपे आभीये कर्तव्ये नाम आतो लोप इति च इत्यनेन अपरम् आभीयं कार्यं यद् क्रियते तस्मिन् कर्तव्ये असिद्धं न भवति अथवा असिद्धवत्वं न भवति तस्य एवं खलु यतोहि यावत्पर्यन्तं वसोः सम्प्रसारणम् इत्यनेन वसु इत्यस्य सम्प्रसारणं न कृतं तावत्पर्यन्तम् अजादिकित्परकत्वं न लप्स्यते यच्च कस्य कृते अपेक्षितम् आतोलोप इति च इत्यस्य कृते अपेक्षितम् एवं खलु अतः तद् असिद्धं न भवति यतोहि सम्प्रसारणमेव यदि असिद्धं तर्हि तु अजादिकित् परतः न लप्स्यते ततः सम्प्रसारणमपि न भविष्यति नैव ततः आतोलोप इति च इत्यस्य प्रवृत्तिरपि न भविष्यति आतोलोप इति च इत्यस्य प्रवृत्तिः यदि न स्यात् तर्हि अनिष्टं रूपं
निश्चयेन लप्स्यते। पपुषः इत्यस्य रूपस्य सिद्धिरेव न भविष्यति तत्र। एवं खलु। अतः तत्र तद् असिद्धं न भवति। कुतः न भवति तदेव कथयति। आल्लोपः क्वसौ, नाम आल्लोपः यः वर्तते केन क्रियते? आतो लोपि इति च। एवं खलु षष्ठाध्यायस्य 4. पादस्य 64तमं सूत्रं वर्तते। तत्तु क्वसौ परतः भवति। क्वसु इति कित् यदा परतः भवति तत्रापि तस्य अजादित्वं यदा सम्पद्यते। क्वसौ सम्प्रसारणे तु शसि इति, सम्प्रसारणं तु शसि इति भिन्नाश्रयात्, भिन्नाश्रयत्वात्। सम्प्रसारणं च यद् वर्तते तत्तु शसिपरत एव प्रवर्तते। अतः भिन्नाश्रयत्वं तत्र वर्तते। एवं खलु। समानाश्रयत्वं द्वयोः आभीययोः नास्ति। एवं खलु। अतः एव तत्र सम्प्रसारणस्य असिद्धत्वं न भवति। अतः असिद्धवदत्राभात् इत्यस्य प्रवृत्तिः तत्र एव यत्र तन्नाम आभीययोः द्वयोः कयोः चित् समानाश्रयत्वं भवति। नाम कार्यं कर्तुं समानमेव निमित्तं भवति, यच्च एधिशाधि जङ्घैः इत्यादिषु अस्माभिः पठितम्। सम्यक्। जङ्घैः इत्यत्रापि अनुदात्तोपदेश इत्यादिसूत्रस्यापि परतः विद्यमानः प्रत्ययः एव तत्र निमित्तं भवति स्म। अतो हे इत्यस्य कृते तु परतः हि इति अपेक्षितम् एव भवति, अन्यथा लोपं कस्य करिष्यति। परन्तु अत्र तथा नास्ति। अत्र भिन्नाश्रयत्वात् असिद्धवदत्राभात् इति नैव प्रवर्तते इति भावः। ततः उच्यते अग्रे आभीये कर्तव्ये इति किम् इति कथयति। नाम आभीये कर्तव्ये तत्र समानाश्रये तस्मिन् कर्तव्ये, तस्मिन् नाम आभीये कार्ये कर्तव्ये तदसिद्धं स्यात्। तदसिद्धं नाम किम् असिद्धं स्यात्? आभीयम् असिद्धं स्यात्। तत्रापि सरलतायै स्पष्टतायै यत्पूर्वं प्राप्तं भवति तस्य असिद्धत्वम् इत्युच्यते। एवं खलु। यद्यपि अयं विषयः अत्र तथा वैखर्या न उक्तः वर्तते, यत् पूर्वं प्राप्यते तस्य असिद्धत्वं भवति इति न उक्तं वर्तते। यद्यपि एवं खलु। अतः आभीये कर्तव्ये इति कुतः उच्यते तद् अपि स्पष्टीभविष्यति। अभाजिरागः इत्यत्र भञ्जेश्चिणि रञ्जेर्घञ् च कृते अभाजि रागः इति प्रयोगद्वयं वर्तते। तत्र भञ्जधातुः भवति। एवं किल। तत्र सूत्रमेव वर्तते। नाम भञ्जेश्चिणि इत्यस्य सूत्रस्य तत्र अर्थः एव अस्माभिः अत्र द्रष्टव्यः स्यात्। नाम तस्य अर्थं पुरस्कृत्य एव अत्र विचारः भविष्यति। किमुच्यते इति चेत् भञ्जेश्च चिणिपरतः विभाषा नाम विकल्पेन नकारलोपः भवति। भञ्जधातुः वर्तते। अभाजि अभञ्जि इति रूपद्वयं भवति। क्व निर्मीयते तत्? तन्निर्मीयते लुङि। तत्रापि लुङि कर्मणि निर्मीयते। यथा अभावी अकारी इत्यादयः प्रयोगाः भवन्ति खलु, तद्वत् इदं प्रयोगद्वयं तत्र भञ्जेश्च चिणि इति सूत्रपठनवेलायाम् अस्माभिः अग्रे पठिष्यते। समीचीनं। तत्र
अभाजि इत्यत्र अभाञ्जि इति स्थितिः जायते वस्तुतः। अभाञ्ज् चिण् इति स्थितिः भवति। तत्र अभाञ्ज् इति एतावान् भागः नैव, अभञ्ज् इति लभ्यते वस्तुतः। यतोहि मूलतः भञ्ज् इति धातुः वर्तते, तत्र अडागमादिकं विधाय अभञ्ज्, ततः परतः चिण् भवति। चिणः परतः अपि यः तिङ् प्रत्ययः भवति तस्य लुक् भवति, चिणो लुक् इत्यनेन। तत्सर्वम् अस्माभिः अग्रे पठिष्यते। अत्र मुख्यः यः विचारः अस्ति तं विचारमादाय एव वयं विमर्शं करिष्यामः। आम्, कथयति इति कथयति रागः, अभाजि रागः इति भञ्जेश्चिणि। तर्हि तत्र रागः नाम भञ्जेश्चिणि इत्यस्य सम्बन्धः वर्तते अभाजि इत्यनेन। समीचीनं। रञ्जेर्घञ् इत्यस्य च सम्बन्धः वर्तते रागः इत्यनेन। सम्यक्। तर्हि अत्र घञ् परतः रागः इति सिद्ध्यति। रागः इत्यत्र रञ्ज इति धातुः भवति। तत्र रञ्ज इत्यस्य नकारलोपः केन क्रियते? बहोर्लोपो नैव, केन? घञ्च भावकरणयोः इत्यनेन क्रियते। चिणि परतः भञ्जधातोः न लोपः, नाम भञ्ज इत्यत्र यः ञकारः श्रूयमाणः भवति खलु, सः नकारस्य सकाशात् लब्धः एव ञकारः भवति। अतः तस्य ञकारस्य भञ्जेश्च चिणि इत्यनेन लोपः भवति। रञ्ज घञ् इत्यवस्थायां नकारलोपः घञ्च भावकरणयोः इत्यनेन लोपः भवति। लोपानन्तरं किं भवति? उभयत्रापि उपधावर्णः अकारः लभ्यते। अभज चिण्, चिणः इ अवशिष्यते। अभज इ, रज इ। तत्र अत उपधायाः इत्यनेन सूत्रेण वृद्धिः भवति। अभाज इ, अभाजि, राज इ, राजि। तत्र चोः भिन्नतोः इत्यनेन जकारस्य कुत्वात्, नाम कुत्वं विधाय गकारः लभ्यते। अतः राग इ, रागः, क्षन्तव्यः, राग घञ्, राग रागः इति रूपं तत्र सिद्धं भवति। नाम उपधावृद्धिः या वर्तते सा तदैव सम्भवति यदा अत्र विद्यमानस्य नकारस्य, नाम प्रयोगद्वये अपि क्रमशः अभञ्ज इत्यत्र, अभञ्ज इ इत्यत्र भञ्जेश्च चिणि इत्यनेन नकारस्य लोपः भवति, अपि च रञ्ज इ इत्यत्र च रञ्ज इत्यत्र यः नकारः वर्तते तस्य च लोपः यदा भवति तदा। कथयति अग्रे भञ्जेश्च चिणि घञ्च भावकरणयोः इति नलोपस्य आभीयस्य। भञ्जेश्च चिणि इति आभीयं वर्तते। षष्ठाध्यायस्य चतुर्थपादस्य त्रयस्त्रिंशं सूत्रं वर्तते। घञ्च भावकरणयोः इत्यपि आभीयं वर्तते। षष्ठाध्यायस्य चतुर्थपादस्य सप्तविंशतितमं सूत्रं वर्तते। एवं खलु? कथयति इति नलोपस्य आभीयस्य अनाभीयायाम् उपधावृद्धौ कर्तव्यायाम्। अत उपधायाः सप्तमाध्यायस्य विषयः सः। एवं खलु? तत्रापि द्वितीयः पादः। तावत्पर्यन्तं तु बाधिकारः नास्ति। बाधिकारस्तु षष्ठाध्यायस्य चतुर्थपादस्य समाप्तिं यावत् एव वर्तते। एवं खलु? अतः तत्र तु अतोपधायाः इति या उपधावृद्धिः वर्तते सा तु अनाभीया वर्तते, आभीया नास्ति। नाम बाधिकारेणान्तर्भवति। कथयति अनाभीयायाम् उपधावृद्धौ कर्तव्यायां न असिद्धत्वं। नाम नलोपस्य यच्च सूत्रद्वयेन
क्रियते। अभाजि इत्यत्र भञ्जेष्ठचिणि इत्यनेन, राग इत्यत्र तत्र घञ्चभावकरणयोः इत्यनेन इति आभ्यां द्वाभ्याम् आभीयाभ्यां यत् नलोपः क्रियते सः नलोपः अतोपधायाः इत्यस्य दृष्टौ असिद्धो न भवति, नाम असिद्धवत्वं न प्राप्नोति। कुतः? यतोहि उपधावृद्धिः इति अनाभीयत्वं नास्ति। यद्यपि उभयोः समानाश्रयत्वं स्यात्, परन्तु समानाश्रयत्वे सत्यपि उभयोः नाम तत्र रञ्जे भञ्जेश्च चिणि इत्यस्य अपि च अतोपधायः इत्यस्य तथैव घञ्चभावकरणयोः इत्यस्य अतोपधायः इत्यस्य च इति उभयत्रापि एकं नाम अतोपधायः इति अनाभीयं सूत्रं तत्र भवति। अतः तद्दृष्टौ नलोपः अयम् उभयत्रापि विहितः सः असिद्धो न भवति, सिद्ध एव भवति। सिद्धः भवति चेत् उपधायाम् अकारः लभ्यते। अकारः यदि लभ्यते तर्हि तस्य दीर्घः भवति। अत एव अभज अभाजी फकारोत्तरवर्ती अ इति उपधारूपः यः वर्तते तस्य दीर्घः भवति। रज राज रा तत्र कुत्वादिकं विधाय राग इति रूपं तत्र सिद्धं भवति। एवं खलु। अतः तत्र एवं प्रकारेण अवगन्तव्यं भवति। नाम भाधिकारे समानाश्रये कर्तव्ये तस्मिन् समानाश्रये कर्तव्ये तदेव असिद्धं भवति। नाम तस्मिन् नाम आभीये समानाश्रये कर्तव्ये तद् आभीयम् एव असिद्धं भवति। आभीयात् बहिर्भूतम् अनाभीयं यद् वर्तते तत्तु असिद्धं, तत्तु असिद्धवत्वकोटौ अत्र न तिष्ठति। तद्दृष्टौ तु सर्वमपि आभीयमिदं सिद्धमेव भवति। एवं खलु। इति आभीये कर्तव्ये इति कुतः उच्यते इत्येतस्मिन् विषये स्पष्टता प्राप्ता। अधुना अन्यं प्रश्नम् उद्भाव्य प्रकारान्तरेण अस्य सूत्रस्य स्पष्टतां कारयन्नस्ति ग्रन्थकारः। तदपि द्रष्टव्यं, तदपि पश्यामः। किं कथयति इति चेत् आभात् इति अभिविधिः किम्? एवं खलु। पश्यन्तु, आङ् अभिविधौ अस्ति इति उक्तमस्ति तत्र। अत एव तत्र कः अर्थः आयातः? भ इत्यस्यापि अधिकारः यावत् पर्यन्तं भवति तद् अभिव्याप्य इति। एवं खलु। यदि तु मर्यादा स्वीक्रियते स्म तर्हि तु भस्य इति अधिकारः यतः आरभ्यते ततः पूर्वम् इत्येव अर्थः लभ्यते स्म। परन्तु तत्र अभिविधौ आङ् स्वीकृतः वर्तते। कुतः? व्याख्यानबलात्। व्याख्यानं च लक्ष्यानुरोधेन भवति। सम्यक्। अत एव किमुक्तम्? आभात् इति अभिविधिः किं? ततः कथयति भाधिकारात् प्राक् इत्युक्ते, नाम भाधिकारः यत्र आरब्धः भवति षष्ठाध्यायस्य चतुर्थपादस्य 49-तमं सूत्रं खलु। ततः पूर्वं नाम भस्येति सूत्रादारभ्य पादसमाप्तिं यावत् इति न, परन्तु भस्येति सूत्रं यत्र वर्तते ततः पूर्वं इत्येव यदि उच्यते तर्हि तु तदेव कथयति भाधिकारात् प्रागित्युक्ते भूयान् इत्यत्र बहोर्लोपो भूच बहोः इति
बहोर्भूभावस्य इदानीम् अस्याः पङ्क्तेः समन्वयनादपि पूर्वं भूयान् इति रूपं स्मरामः। तद्धितप्रकरणे पठितमस्ति। तद्धितप्रकरणे बहोर्लोपो भूजबहोः इति सूत्रं पठितं वर्तते। ततः प्राक्तनप्रकरणेषु च ओर्गुणः समासेषु च ओर्गुणः इति सूत्रमपि विस्तरेण पठितं वर्तते। बहोर्लोपो भूजबहोः इत्यपि सूत्रं पठितं वर्तते। भवन्तः स्मरेयुः, अतः तस्य स्मरणम् अत्र आवश्यकमस्ति। तत्र भूयान् भूमा भूयान् इति रूपद्वयं यदस्माभिः साधितं वर्तते तस्य प्रकृते स्मरणं नितान्तमपेक्षितम्। तत्र किमुच्यते बहोर्लोपो भूजबहोः इत्यनेन इति चेत् बहोः परयोः इमेयसोः अर्थात् इमनिच् प्रत्ययः इयसुन् च प्रत्ययः यदा परतः भवति तदा बहु इत्यस्य शब्दस्य स्थाने आदौ तु इमनिच् अपि च इयसुन् इत्यनयोः लोपः भवति। बहोः च स्थाने भू इति आदेशः भवति। कः आदेशः? भू इति। भूमा भूयान् इति रूपं सिद्धं भवति। एवं खलु। तर्हि इयसुन् इति प्रत्ययपक्षे तत्रापि आदेः परस्य इति कृत्वा भूयान् इत्यत्र इयसुन् इति यः वर्तते तस्य इयसुनः आदेः परस्य इति न आदेः लोपः भवति। एवं खलु। एवं तर्हि भू इयसुन् अर्थात् भू यस् वस्तुतः इयस् इति भवति परन्तु भू यस् इति भवति। भूयस् इति शब्दः सिद्धः भवति। सुप्रत्ययः विभक्तिकार्ये कर्तव्ये प्रथमपुरुषस्य एकवचने भूयान् इति रूपं सिद्धं भवति। एवं खलु इति तद्धितेषु अस्माभिः सविस्तरं पठितं। तत्र कथयति, पुनः तां पङ्क्तिमनुसरामः। नाम भादिकारात् प्राक् इत्येव यदि उच्येत तर्हि कथयति भूयान् इत्यत्र बहोर्लोपो भूजबहोः इति। पश्यन्तु सूत्रं क्व अस्ति? षष्ठाध्यायस्य चतुर्थपादस्य 58-उत्तरशततमं सूत्रमिदं वर्तते। किं? बहोर्लोपो भूजबहोः इति। इति बहोः भूभावस्य, नाम बहु इत्यस्य स्थाने भू इति आदेशः खलु तत्र कृतः। बहोः भूभावस्य ओरुगुणे कर्तव्ये, नाम तत्र यः भू इति अस्ति तस्य ऊकारस्य ओरुगुणे कर्तव्ये, नाम ओरुगुणः इत्यनेन नाम गुणः यदि तत्र कर्तव्यः स्यात्, वस्तुतः गुणः तत्र न भवति, तथापि ओरुगुणे कर्तव्ये असिद्धत्वं न स्यात्। नाम तस्य असिद्धत्वं न भवेत्। कस्य? बहोः स्थाने भू इति आदेशः यः कृतः वर्तते, बहु इति शब्दस्य स्थाने यः भू इति आदेशः कृतः वर्तते तस्य असिद्धत्वं न स्यात्। एवं खलु। असिद्धत्वं यदि न स्यात्, नाम असिद्धत्वं तत्र अपेक्षितम्। असिद्धत्वं यदि न स्यात् तर्हि ओर्गुणः इत्यस्य प्रवृत्तिः स्यात्। प्रवृत्तिः यदि स्यात् तर्हि तत्र भोयान्, एवं खलु, प्रथमपुरुषस्य एकवचने भोयान् इति अनिष्टं रूपं भविष्यति। तदेव कथयति असिद्धत्वं न स्यात्। भस्य इति सूत्रात् ऊर्ध्वभावित्वात् इत्यलं। नाम एतद्विधिद्वयमपि यद् वर्तते, किं? बहोर्लोपो भूजबहोः इति ओर्गुणे इति च यद् आभीयं वर्तते वस्तुतः, परन्तु विचारः अस्माकं क्व प्रचलति? विचारः अस्माकं चलति यदि भाधिकारम् अभिव्याप्य इति अर्थं न स्वीकुर्यामः, परन्तु भाधिकारात् पूर्वम् एव इति यदि अर्थं स्वीकुर्यामः तर्हि तत्र प्रकृते भोर्लोपो भूजबहोः इत्यनेन यः भू इति आदेशः कृतः सः असिद्धः स्यात्। असिद्धः यदि स्यात् तर्हि
नाम तस्य असिद्धत्वं न स्यात्। असिद्धत्वं यदि न स्यात् तर्हि तस्य असिद्धत्वं यदि न स्यात् तर्हि कोऽर्थः? नाम सिद्धत्वं स्यादित्येव अर्थः खलु। सिद्धवत्वं यदि अस्ति तर्हि तु ओर् गुणः इत्यनेन तत्र प्रवर्तनीयं। प्रवर्तते चेत् अनिष्टं रूपम्। असिद्धत्वम् अपेक्षितं चेत् तर्हि भस्य इत्यस्य अधिकारे तत्र एतद्विधिद्वयमपि अन्तर्भवेत्। किं? बहुर्लोपो भूजबहोः अपि च ओर् गुणे इति। तदर्थं तत्र आभात् इत्यत्र यः आङ् इति स्वीकृतः अस्ति अस्माभिः, सः आङ् तत्र अभिविध्यर्थकः एव ग्राह्यः इति। एवं खलु। अतः तथा चेत् आभियम् इदं द्वयमपि भवति। अतः ओर्गुणे कर्तव्ये बहोर्लोपो भूच बहोः इत्यनेन यः भू आदेशः बहुस्थाने क्रियते तस्य असिद्धत्वं भवति। असिद्धत्वम् अस्ति तर्हि तत्र भू अपि नास्ति, भू इति नास्ति, तर्हि गुणः कस्य कर्तव्यः? एवं किल। गुणः न कस्यापि कर्तव्यः इति भावः। एवं किल। इति अस्ति अत्र कश्चन विचारः। अतः चतुर्थाध्यायसमाप्तिं यावत् आभीयं स्वीकर्तव्यमेव, मन्तव्यमेव। तेन एव तत्र नाम अत्र लक्ष्यानुरोधेन आचार्यस्य च व्यवहारेण तत्र आभीयम् इति षष्ठाध्यायस्य चतुर्थपादस्य परिसमाप्तिं यावत् स्वीक्रियते। न तु भस्य इति 39 यत् सूत्रं भस्य ततः पूर्वमेव आभीयम् इति तु तत्र न स्वीकर्तव्यम्। एवं खलु। इत्यस्ति कश्चन विशेषः अत्र। कथयति अग्रे। इति वुकः असिद्धत्वात् इति। अधुना आगत्य तत्र मूलस्य पङ्क्तिं नाम सम्यक्तया सूक्ष्मतया असिद्धवदत्राभात् इति सूत्रं विविधैः उदाहरणैः विविधैः दलप्रयोजनैः बोधयित्वा अधुना प्रकृते यः विचारः अस्ति तं विचारं प्रति आगच्छति। इति वुकः असिद्धत्वात्। मूले उक्तं खलु। इति वुकः असिद्धत्वात् उङि प्राप्ते। वुक् क्वा अस्ति इति चेत् 88तमं सूत्रं भवति अस्मिन्नेव पादे आभीये। ततश्च उवङ् क्वा अस्ति इति चेत् 74तमे पादे वर्तते। कः? उवङ्। एवं किल। तत्र वुकः असिद्धत्वं भवति। वुकः असिद्धवत्वं चेत् उवङ् तत्र भवति। तदेव अग्रे कथयन्नस्ति। वुकः आभीयस्य अचिष्णुधात्वित्युवङि आभीये कर्तव्ये। उभयमपि आभीयं वर्तते। उभयोः समानाश्रयत्वमपि वर्तते। समानम् आश्रयम् आदाय एव द्वयोः प्रवृत्तिः भवति। कथयति आभीये कर्तव्ये असिद्धतया। कस्य असिद्धतया? वुकः असिद्धतया। उकारस्य उवङि उकारस्य उवङ् भवति। बो भुव लघुपदगुणे नैव बभोव बभुव तदनन्तरं लघुपदगुणः पुगन्तलघुपदस्य च बभोव इति प्राप्ते सति इत्यर्थः। बभोव इति तु नापेक्षितं, तत्तु अनिष्टं रूपमेव। समीचीनम्। अग्रे कथयति वुग्विधिस्तु गुणवृद्धिबाधकत्वेन चरितार्थ इति भावः। एवं खलु। नाम वुग्विधिः यः क्रियते नाम अत्र वुगेव अपेक्षितः। कुतः? यतोहि तत्र चारितार्थ्यं भवति वुग्विधेः। किं निमित्तं नाम किं कार्यं कर्तुं
गुणः नापेक्षितः, वृद्धिः वा नापेक्षिता। प्रकृते बभूव इत्यवस्थायां तत्र वुकि सति भू इति इगन्तस्य यः गुणः प्राप्यमाणः आसीत् सः न भवति सार्वधातुकार्धधातुकयोः इत्यनेन। वा न वा? अतः तत्र वुका प्रकृते गुणस्य बाधः भवति, वृद्धेः च अपि बाधः भवति इति कथयति एषः। अयञ्च विषयः अस्माभिः भुवौ उग्लुङ्लिटोः इति सूत्रपठनसमये एव पठितः आसीत्, भवन्तः स्मरेयुः। भुवः वुगागमः स्यात् लुङ्लिटोः अचि, तत्र उक्तं नित्यत्वात् वुक् गुणवृद्धिः बाधते इति। भू इत्यवस्थायामेव सार्वधातुकार्धधातुकयोः इति प्रवर्तते, नाम गुणं कर्तुम् उद्युक्तं भवति, परन्तु तस्य तत्र वुक् यदि आगतः तर्हि वुका व्यवधानेन सः गुणः न भवति। एवमेव वृद्धिरपि न भवति, अचोण्यणिति इत्यनेन वृद्धिरपि न भवति। परन्तु प्रकृते तु वुकः असिद्धत्वात् उवङ् प्राप्यमाणः अस्ति इत्यस्ति समस्या। असिद्धवदत्राभात् इत्यनेन, असिद्धवदत्राभात् इत्यनेन अत्र किमपि समाधानं न जातं वर्तते, परन्तु समाधानं यत् कृतमासीत् तस्य समाधानस्यापि नाशः जायमानः अस्ति। यद्यपि अन्यत्र तु भवता असिद्धवदत्राभात् इत्यनेन बहुत्र व्यवस्थाः कृताः, परन्तु प्रकृते नाम तत्र बभूव इति प्रयोगसन्दर्भे तु अनिष्टं रूपम् एव लभ्यमानं वर्तते। वुकः असिद्धत्वात् उङः प्राप्त्या, तर्हि किं तादृशं कर्तव्यं कार्यं येन प्रकृते तत्र इदम् असिद्धत्वम् अत्र न प्रवर्तेत, अथवा इदम् असिद्धवत्वम् अत्र न प्रवर्तेत इति चेत् तत् अग्रे वक्ष्यते, उच्यते च। वार्तिकम् अस्ति, अत एव तत्र वार्तिककृता अयम् अभावः दृष्टः। असिद्धवदत्राभात् इति सर्वत्र प्रवृत्तं, बभूव इत्यत्रापि तस्य प्रवृत्तिः जायमाना वर्तते, परन्तु प्रकृते तु तस्य प्रवृत्तिः नापेक्षिता। यदि तस्य प्रकृते प्रवृत्तिः भविष्यति तर्हि तु क्लेशः भविष्यति। अतः तत्र अग्रे उच्यते, वार्तिकमस्ति, वुग्युटा वुवङ्यणो सिद्धौ वक्तव्यौ। वार्तिकस्य पदच्छेदः द्रष्टव्यः। वुग्युटौ एवं खलु, प्रथमाविभक्तेः द्विवचनान्तम् इदं भवति। वुक् च युट् च वुग्युटौ इतरेतरयोगद्वन्द्वः भवति। उवङ्यणोः, उवङ् च यण च उवङ्यणौ तयोः उवङ्यणोः। सम्यक्। प्रकृते सप्तमी विभक्तिः भवति, सप्तमीविभक्तेः द्विवचनं। सिद्धौ वक्तव्यौ इति, सिद्धौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति, वक्तव्यौ इत्यपि प्रथमाविभक्तेः द्विवचनान्तं भवति। एवं खलु। तत्र कोऽर्थः वार्तिकस्य? वार्तिकस्य अर्थः स्पष्टः अस्ति, अतः व्याख्यात्रात् एतावदेव उक्तं, यथासङ्ख्यम् अन्वयः। अर्थात् वुग् एवं
उवङ्यणोः कर्तव्यतायां वुग् युटौ सिद्धौ भवतः असिद्धौ न भवतः। अत्र वुक् इत्यस्य सम्बन्धः उवङा वर्तते, युट् इत्यस्य सम्बन्धः च यणा वर्तते, एवं खलु। अतः वुकि कर्तव्ये उवङादेशे कर्तव्ये वुक् सिद्धः। वुक् सिद्धश्चेत् उवङ् भवितुं नार्हति। कुतः? उकारान्तता न लप्स्यते। एवमेव यणि कर्तव्ये युट् सिद्धः वर्तते। तस्य उदाहरणम् अनुपदमेव अग्रे ज्ञास्यते, स्पष्टीकरिष्यते, एवं खलु। तत्र अग्रे आगमिष्यन्ति उदाहरणानि। यथा उपदीदीये, उपदिदीयाते, उपदेदीरे एतादृशानि उदाहरणानि अग्रे पठिष्यन्ते, अथवा उदाहरणान्तराणि अपि कौमुद्यां भवितुम् अर्हन्ति। तानि सर्वाणि अपि अग्रे अस्माभिः अवलोकयिष्यन्ते। सम्यक्। तर्हि युटः यणः तु प्रसङ्गः यदा आगमिष्यति तदा द्रक्ष्यामः। सद्यः वार्तिके वुकः उवङः च सम्बन्धं संस्थाप्य अस्माभिः दृष्टिः कर्तव्या वर्तते, एवं खलु। तर्हि तत्र वुक् सिद्धः भवति उवङः कर्तव्यतायां। नाम यदि उवङ् तत्र प्राप्यमाणः वर्तते, नाम असिद्धवदत्रापहात् इत्यनेन वुकः असिद्धत्वेन उवङ् प्राप्यमाणः वर्तते, तर्हि तादृश उवङः कर्तव्यतायां, नाम सः उवङ् यदि तत्र जायमानः भवति तर्हि सः वुक् सिद्धः एव वक्तव्यः, असिद्धः न वक्तव्यः, एवं खलु। तर्हि सः सिद्धः एव यदि अस्ति तर्हि तु उवङः प्रवृत्तिः भवितुं नार्हति, सूत्रां भवितुं नार्हति। अतः अधुना एतद्वार्तिकद्वारा उवङ् अत्र न भवति, अपि तु वुगेव भवति। अतः तत्र बभूव इति रूपं सिद्धं भवति। बभूव अ। अन्यानि च अभ्यासकार्याणि, द्वित्वादीनि च कार्याणि सर्वाणि एतावता अस्माभिः साधितानि वर्तन्ते। अत्र सूत्रस्य अप्राप्तिव्याजेन असिद्धवदत्रापहात् इति सूत्रं बोधितवान् अस्ति ग्रन्थकारः। सम्यक्। एवञ्च यत्र यत्र अस्य वस्तुतः प्रयोजनं भविष्यति अग्रे, क्व एधिशाधि इत्यादिषु प्रकरणेषु अग्रे एधिशादिः इत्यादीनि रूपाणि यत्र यत्र साधयिष्यन्ते, अथवा जङ्घैः इत्यादीनि च साधयिष्यन्ते, तत्र तत्र इदं सूत्रमस्माभिः स्मर्तव्यं भविष्यति। एतस्य स्मरणेन च अस्माभिः कार्याणि कर्तव्यानि भविष्यन्ति। यद्यपि बहोर्लोपभूचबहोः इत्यत्र तद्धितपठनवेलायामपि तत्र काचित् पङ्क्तिः व्याख्यायाम् अस्माभिः पठिता आसीत्। अपि च इतः पूर्वं तत्र तत्र प्रसङ्गवशात् किञ्चित् अस्य श्रवणं प्रकरणेषु अस्माकं जातम् आसीत्, परन्तु तत्तु सर्वं पूर्णतया स्फुटं स्यात् यदा अस्माभिः असिद्धवदत्रापहात् इति सूत्रं पूर्णतया अत्र दलप्रयोजनपूर्वकम् अवगतं स्यात्। सम्यक्। अत एव यत्र यत्र असिद्धवदत्रापहात् इत्यस्य प्रसङ्गः उपस्थितः तत्र तत्र अस्माभिः उक्तं, तत्र तत्र अस्माभिः सामान्यतया एतावता उक्तं, विशेषस्तु असिद्धवदत्रापहात् इति सूत्रपठनात् परमेव अस्माकं स्फुटः भविष्यति इति च तत्र तत्र अस्माभिः उक्तमेव। सम्यक्। एवञ्च तत्र लिट्लकारस्य प्रथमपुरुषस्य एकवचनस्थं केवलं क्रियापदम् एतावता अस्माकं क्रमे सिद्धं वर्तते। समीचीनम्। अन्यानि यानि क्रियापदानि अत्र वर्तन्ते तानि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च निर्गुणैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरान्। पूर्वार्धे कथिताः स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः।
एवञ्च भुवादिप्रकरणस्य अस्य अस्माकं क्रमे पञ्चदशः एषः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।